दशकम् 80 नारायणाखिलगुरु भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द श्री हरये नमः। सत्राजितस्त्वमतलुब्धवधर्कलब्धं दिव्यं स्यमन्तकमनिं भगवन्नयाचीः तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयि रतां चलतो विवोढुम् अधत्तं तं तुभ्यं मणिभरमनेनाल्पमनसा प्रसेनस्तद्भ्राता गलभुवि वहन् प्राप मृगयाम् अहन्नेनं सिंहो मणिमहसि मां सभ्रमवशात् कपीन्द्रस्तं हत्वा मणिमपि च भालाय ददिवान् शशंसुसत्राजित् गिरमनुजनात् स्वामनिहरं जनानां पीयूषं भवति गुणिनां दोषकनिका ततः सर्वज्ञोऽपि स्वजनसहितो मार्गनपरः प्रसेनं तं दृष्ट्वा हरिमपि कदोभूकपि गुहाम् भवन्तमवितर्कयन् नतिवया स्वयं जाम्बवान् मुकुन्दशरणं हि मां कय्यरोधुमित्यालपन् विभो रघुपते हरे जय जयेत्यलं मुष्टिभिः चिरं तव समर्चनं व्यदितभक्तचूडामणिः बुद्ध्वा तेन दत्ता नवरमणिं वरमणिं च परिगृह्णन् अनुगृह्णन्नमुमागात् सपदि च सत्राजिते मणिं प्रादाः तदनु सकलु व्रीला लोलो विलोल विलोचना दुहितरमहो धीमान् भामां गिरैव परार्पिताम् अदितमणिना दुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्यै वाधान्मणिं गहनाशयः व्रीलाकुलां रमयते त्वयि सत्यभामां कौन्तेयदाः कथयात कुरून् प्रयाते ईगान्धिनेयकृतवर्म गिरा निपात्य सत्राजितं शतधनुर्मणिमाजहार शोकात् कुरूनुपगतामवलोक्य कान्तां हत्वा धृतं शतधनुं समहर्षयस्तां रत्ने सशङ्क इव मैथिलगेहमेत्य रामो गदां समशिशिक्षितधार्तराष्ट्रम् अक्रूर एष भगवन् भवतीच्छयैव सत्राजितकुचरितस्य ययो जहिंसाम् अक्रूरतो मणिमनाहृतवान् पुनस्त्वं तस्यैव भूतिमुपधातुमिति ब्रुवन्ति भक्तस्त्वयि स्थिरतरः स हि गान्धिनेयः तस्यैव का पतमते कथमीश जाता विज्ञानवान् प्रशमवानहमित्युदीर्णं गर्वं ध्रुवं शमयितुं भवता कृतैव यातं भयेन कृतवर्मयुतं पुनस्त माहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे विनिधाय तुष्यन् भामाकुचान् तरशयः पवनेशपायाः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द।